राजो वाच अनाद्य विद्योपहतात्म संविदः तन्मूल संसार परिश्रमातुराः यदृच्छयेहोपसृतायमाप्नुयुः विमुक्तिदो नः परमो गुरुर्भवान् जनो भुदोऽयं निज कर्म बन्धनः सुखेच्छया कर्म समीहते सुखम् यत्सेवया ताम् विधुनोत्यसन्मतिम् ग्रंथिं स भिन्द्यात् हृदयं स नो गुरुः यत्सेवयाग्नेरिव रुद्ररोदनम् पुमान् विजह्यान्मलम् आत्मनस्तमः भजेत वर्णम् निजमेष सोऽव्ययो भूयात् स ईशः परमो गुरोर्गुरुः न यत्प्रसादायुत भागलेशम् अन्ये च देवा गुरवो जना स्वयम् कर्तुं समेताः प्रभवन्ति पुंसः तमीश्वरं त्वां शरणं प्रपद्ये अचक्षुरन्धस्य यथाग्रणीः कृतः तथा जनस्याविदुषो बुधो गुरुः त्वम् अर्कदृक् सर्वदृशां समीक्षणो भृतो गुरुर्नः स्वगतिं बुभुत्सताम् जनो जनस्यादिशते सतीं मतिम् यया प्रपद्येत दुरत्ययम् तमः त्वम् त्वव्ययम् ज्ञानम् अमोघमञ्जसा प्रपद्यते येन जनो निजम् पदम् त्वम् सर्वलोकस्य सुहृत्प्रियेश्वरो ह्यात्मा गुरुः ज्ञानम् अभीष्टसिद्धिः तथापि लोको न भवन्तम् अन्धधीः जानाति सन्तम् हृदि बद्धकामः तम् त्वामहम् देववरम् वरेण्यम् प्रपद्य ईशम् प्रतिबोधनाय छिन्द्यर्तदीपैः भगवन्वचोभिः ग्रन्थीन् हृदयान् विवृणुस्वमूकः।